ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तम् गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपारकरुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारम् प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्तिः। गतवर्गे वेदांत विषये किंचित परिचयं प्राप्तवन्तः। वेदांतः कः, उपनिषद का प्रमाणं किं, पुरुषार्थाः कतिविधाः, प्रस्थानत्रयमिति किम् इति वेदांत संबंधिनः
शब्दानां तथा वेदान्तः किमर्थं पठितव्यः, अध्ययन वेदान्तस्य अध्ययनं किमर्थं कर्तव्यः, वेदान्तज्ञानेन किं प्रयोजनम् इति दृष्टवन्तः। यत् सर्वाभिः उपनिषद्भिः प्रतिपाद्यते तदेव बहुभिः ग्रन्थैः प्रतिपादितं भवति। प्रकरणग्रन्थः इत्युक्ते अनेके प्रकरणग्रन्थाः सन्ति। तत्त्वबोधः आरभ्य सर्ववेदान्तसार सिद्धान्तसारसंग्रह पर्यन्तम् अनेके प्रकरणग्रन्थाः सन्ति। वेदान्ततत्त्वं, ब्रह्मैक्यतत्त्वं प्रकरणग्रन्थैः अपि प्रतिपादितं भवति। अनेकेषु प्रकरणग्रन्थेषु एकः लघुतम प्रकरणग्रन्थः एकश्लोकी। एकश्लोकेन अपि वस्तु प्रतिपादनं संभवति इति उदाहरणार्थम् एषः ग्रन्थः वर्तते, एकश्लोकी। अस्मिन् प्रकरणग्रन्थे यः संवादः वर्तते याज्ञवल्क्यजनकयोः बृहदारण्यके, तदेव श्लोकरूपेण वर्तते। पश्यतु, बृहदारण्यकम् इति एका बृहत् उपनिषत् अस्ति। तत्र बृहदारण्यके चतुर्थ अध्यायस्य तृतीय ब्राह्मणरूपेण तत्र याज्ञवल्क्यजनक संवादः वर्तते। चतुर्थ अध्यायः तृतीय ब्राह्मण, तत्र संवादः याज्ञवल्क्यजनकः संवादः वर्तते। याज्ञवल्क्य किं ज्योतिः अयं पुरुष इत्यादि ज्योतिः सम्राडिति होवाच। आदित्येनैवायं ज्योतिषा आस्ते पल्लयते कर्म कुरुते विपल्येति इत्येव मयि वेत् तत् याज्ञवल्क्यस्य इति आरभ्य अस्मिन् ब्राह्मणे 38 मन्त्राः सन्ति। 38 मन्त्राः सन्ति अस्मिन् ब्राह्मणे। तेषां सारः, तत्त्वसारः एव संक्षेपरूपेण आचार्येण शंकर भगवत्पादैः प्रकरणरूपेण प्रकटीकृतं भवति अस्मिन् प्रकरणग्रन्थे। प्रकरणग्रन्थस्य नाम एकश्लोकी। एकश्लोकी इति अस्य पदस्य व्युत्पत्ति कथं भवति इति चिन्तनं कुर्मः चेत्, यथा दशानां श्लोकानां समाहारः 10 श्लोकी भवति, शतानां श्लोकानां समाहारः 100 श्लोकी, तद्वत् एकस्य श्लोकस्य समाहारः एकश्लोकी भवति। सर्वैः व्याकरण छात्रैः कथम् एकश्लोकी इति पदस्य व्युत्पत्तिः भवति इति ज्ञातुं शक्यते। मया संस्कृतकक्षायां
मया पाठितं भवति। संस्कृतकक्षायां कथं व्युत्पत्तिः भवति इति पाठिता अस्ति मया। तदितार्थोत्तरपदसमाहारे च इति पाणिनिसूत्रचर्चा समये अस्माभिः दृष्टं 2151 द्विगुरेकवचनम् इति सूत्रेण समाहार द्विगुः नपुंसकम् एकवचनं भवति 241 इति स्मर्यते। किन्तु तत्र एकं वार्तिकमपि आसीत् अस्ति। अकारान्ता उत्तरपद द्विगोः स्त्रियां भाष्यते इति। द्विगोः इति सूत्रेण स्त्रीलिङ्गप्रत्ययः ङी प्रत्ययः भवति। ङी प्रत्ययं योजयित्वा एकश्लोकी इति प्रातिपदिकं सिद्ध्यति। एकश्लोकी इति प्रातिपदिकं तत् नदीशब्दवत् भवति। एकश्लोकी नदी शब्दः भवति। नदी नद्यो नद्यः तद्वत्। अतः समाहार द्वन्द्वसमासः। समाहार द्वन्द्व तदितार्थोत्तरपदसमाहारे च सूत्रेण तत्सूत्रं विस्तारेण अस्माभिः दृष्टं समासकक्षायां। भवतु यदि स्मर्यते तर्हि सम्यक् भवति। अथवा अपि कापि चिन्ता मास्तु। भवतु। एकश्लोकी इति अस्य ग्रन्थस्य प्रणेता कः? शङ्कराचार्यः इति मन्यते सम्प्रदाये। शङ्करभगवत्पादैः एव कृतः इति। अत्र पश्यतु, यथा उपनिषत्सु यथा गीतायामपि गुरुशिष्यसंवादरूपेण तत्त्व उपदेशः भवति, तद्वत् अत्रापि भवति। यथा मुण्डक उपनिषदि अंगिराः आचार्यः, शौनकः शिष्यः। अंगिराः अंगिराः इत्युक्ते न तु बहवः आचार्यः, केवलम् एकः एव आचार्यः, तस्य नाम अंगिराः। अंगिरस् इति प्रातिपदिकम्। यथा भेदस् नचिकेतस्, तस्य प्रथमा विभक्ति एकवचनं वेदाः नचिकेताः भवति, तद्वत् अंगिराः आचार्यः, शौनकः शिष्यः। तयोः संवादरूपेण मुण्डकोपनिषद् वर्तते किल। कठोपनिषदि यमधर्मराजः गुरुः, नचिकेताः शिष्यः। तयोः संवादरूपेण कठोपनिषदि तत्त्वप्रतिपादनं क्रियते। प्रश्नोपनिषदि अपि संवादरूपेण एव वर्तते। तत्र तु एकः आचार्यः पिप्पलादः, शिष्याः तु षट् शिष्याः। कबन्दी, भार्गव, कौसल्य, गार्ग्य, सत्यकाम, सुकेश इति षट् शिष्याः सन्ति। तयोः संवादरूपेण तत्रापि वर्तते तत्त्व उपदेशः वर्तते। यद्यपि पश्यतु, केनोपनिषदि या उपनिषद् अस्माभिः प्रतिवारं पठनं भवति, केनोपनिषदि आचार्यस्य नाम तथा शिष्यस्यापि नाम न उक्तं भवति। तथापि तत्रापि गुरुशिष्यसंवादरूपेण एव तात्पर्य प्रतिपादनं वर्तते भवति। भगवद्गीतायां तु वयं जानीमः, तत्र कृष्णार्जुनसंवादरूपेण वर्तते। अतः संशय निवृत्तिद्वारा अज्ञान अपनयनेन एव सम्यक् ज्ञानोत्पत्तिः भवति इति कारणात् शिष्यस्य आचार्य उपासनम्, आचार्यस्य समीपं गत्वा आचार्योपासनं, परिप्रश्नः च अति आवश्यकं भवति। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवा अपि। शिष्यस्य आचार्योपासनं परिप्रश्नः च अति आवश्यकं भवति।
किमर्थम् इति पृच्छेत् नापृष्टः कस्यचित् ब्रूयात् इति वाक्यानुसारं ये शिष्याः ज्ञातुम् इष्ट्वा पृच्छन्ते ते अधिकारिणः एव उपदेशार्हाः भवन्ति। कः अधिकारी इति पृच्छेत् यः वस्तु वस्तुज्ञानं यः इच्छति सः गुरुं प्रति गत्वा पृच्छति, सः एव अधिकारी भवति। यथा सवित्पानिः श्रोत्रियं ब्रह्मनिष्ठं गच्छेत् तद्विज्ञानार्थम् इति श्रुतिवाक्यम् अस्ति। अतः अधिकारिणः एव उपदेशार्हाः भवन्ति। अंधकार निवर्तकं गुरुं विना अज्ञाननाश असंभवात्। गुरु शिष्य संवाद रूपेण ज्ञान प्रतिपादन क्रिया भवति। गुरुं विना कथं ज्ञानोत्पत्तिः भवति, कथम् अज्ञाननाशः संभवति, न संभवति किल। अतः अज्ञाननाश असंभवात् गुरुं विना। अतः एव शिष्यः गुरुं प्रति गच्छति, प्रश्नं पृच्छति, तयोः संवादरूपेण एव ज्ञानप्रतिपादनं भवति। अतः एव सर्वासु उपनिषत्सु प्रकरणग्रन्थेषु अपि गुरुसंवादरूपेण तत्त्वप्रतिपादनं भवति। अस्मिन् लघुतमप्रकरणग्रन्थे अपि गुरुशिष्यसंवादरूपेण आत्म उपदेशः भवति। यद्यपि तयोः नाम न निर्दिष्टं भवति, तथापि गुरुः अस्ति, शिष्यः अस्ति। तयोः संवादरूपेण एकश्लोकी भवति। इदानीं प्रकरणम् एकवारं पठामः। किं ज्योतिस्तव भानुमानहनिमे रात्रौ प्रदीपादिकम्। किं ज्योतिस्तव भानुमान हनिमे रात्रौ प्रदीपादिकम्। स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याहि मे। स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याहि मे। चक्षुस्तस्य निमीलनादिसमये किं धीर्धियो दर्शने। चक्षुस्तस्य निमीलनादिसमये किं दर्शने। किं तत्राहमतो भवान् परमखं ज्योतिस्तदस्मि प्रभो। किं तत्राहमतो भवान् परमखं ज्योतिस्तदस्मि प्रभो। श्लोकस्य सन्धिविच्छेदं कृत्वा पदज्ञानं तथा अन्वयज्ञानं भवति। किं ज्योतिः तव भानुमान् अगनिमे भानुमान् रात्रौ प्रदीपादिकं स्यादेवं रविदीपदर्शनविधौ किं ज्योतिः आख्याहि मे। चक्षुः तस्य निमीलनादिसमये किं धियः दर्शने किं तत्र अहम्। अतः भवान् परमकं ज्योतिः तत् अस्मि प्रभो इति सन्धिविच्छेदं कृत्वा अन्वयः भवति। विस्तारेण पश्यामः कथं कः अर्थः वाक्यस्य इति। अत्र एकः अधिकारी शिष्यः वर्तते।
शिष्यः कः शिष्यः शासनयोग्यः शिष्यः सः गुरुं प्रति गत्वा आत्मज्ञानं याचितवान् पृष्टवान् पृच्छति हे गुरु येन सर्वं भाति तत् किं कीदृशवान् सः अहं कः हू एम ऐ अहं कः सर्वस्य ज्ञानं येन भवति तत् किम् इत्यादि रूपेण अन्यरूपेण वा प्रश्नः शिष्येन क्रियते इति कल्पना करणीया शिष्यः गच्छति गुरुं प्रति प्रश्नं पृच्छति इति कल्पना एतावत् इति एतेन रूपेण अथवा अहं कः कीदृशवान् सः तत्त्वं किम् आत्मतत्त्वम् इति प्रश्नः शिष्येन क्रियते इति कल्पना करणीया किमर्थं करणीया कल्पना अत्र न उक्तम् अतः करणीया कल्पना एव येन प्रकारेण प्रश्नः क्रियते तदनुसारम् आचार्यस्य प्रतिवचनं भवति किल अतः अहं कः हू एम ऐ इति पृष्टवान् शिष्यः इति कल्पनां कर्तुं शक्यते एव अहं कः इति तज्ज्ञानार्थमेव शिष्यः गुरुं प्रति गच्छति गत्वा पृच्छति अतः अहं कः इति शिष्यस्य कल्पना इति मन्तुं शक्यते प्रश्नस्य शिष्यस्य प्रश्नस्य प्रतिवचनरूपेण आचार्यः आचार्येण अपि प्रतिप्रश्नः क्रियते प्रश्नस्य शिष्यस्य प्रश्नस्य प्रतिवचनम् आचार्येण प्रतिप्रश्नरूपेण क्रियते यत् प्रथम प्रश्नः न तु शिष्यस्य तत्तु प्रतिप्रश्नः आचार्यस्य आचार्यः शिष्यः पृच्छति किं पृच्छति अहं कः इति पृच्छति तत्तु शिष्यस्य प्रश्नः आचार्यः उत्तरं न दत्त्वा प्रतिप्रश्नं करोति किं तत् किं ज्योतिः तव किं ज्योतिः हे प्रिय शिष्य तव ज्योतिः किं तव ज्योतिः न तो ज्योति मुखर्जी तव ज्योतिः किं प्रतिवचन रूपेण प्रश्नः क्रियते अत्र आचार्यः तव ज्योतिः किम् इति प्रश्नः प्रश्नस्य अर्थः कः प्रश्नस्य अर्थः यत् ज्योतिः विना इत्युक्ते प्रकाशं ज्योतिः ज्योतिस् सकारान्त नपुंसकलिङ्गशब्दः ज्योतिः इत्युक्ते प्रकाशं विना कस्यापि दर्शनं न सम्भवति किल ज्योतिः विना कस्यापि दर्शनं न भवति न सम्भवति प्रकाशः अस्ति चेदेव कस्यापि पदार्थस्य दर्शनं सम्भवति कस्यापि पदार्थस्य दर्शनं सम्भवति अन्धकारे पदार्थः दृश्यते वा न दृश्यते किमर्थं न दृश्यते प्रकाशः नास्ति प्रकाश अभावः एव अन्धकारः अन्धकारे पदार्थः न दृश्यते करणभावे अपि प्रकाश अभावात् कस्यापि विषयस्य दर्शनं न सम्भवति पश्यतु चक्षुः अस्ति वा अस्ति चक्षुः अस्ति तथापि अन्धकारे प्रकाश अभावत्वात् विषयदर्शनं तथा ज्ञानं सम्भवति वा न सम्भवति करणम् अस्ति इन्द्रियमस्ति चक्षुरिन्द्रियमस्ति तथापि अन्धकारे विषयदर्शनं न सम्भवति विषयज्ञानं न सम्भवति प्रकाश अभावत्वात् विषयदर्शनं तथा ज्ञानं च न सम्भवति अतः अत्र आचार्यः पृच्छति तव ज्योतिः किम् इत्युक्ते येन त्वं दृश्यते तत् किं वदतु इति आचार्यस्य प्रतिप्रश्नः शिष्यस्य प्रश्नस्य प्रतिवचनम् अत्र शिष्यः तु बुद्धिमान् अधिकारी शिष्यः झटिति उत्तरं ददाति अहनी भानुमान्
किं ज्योतिः तव इति आचार्यस्य प्रश्नः, शिष्यस्य उत्तरम् अगनि भानुमान्। अगनि भानुमान् मे मम मम अगनि भानुमान्। अगनि इत्युक्ते दिवा, ड्यूरिंग द डे टाइम अहम् अगनि। भानुमान् एव, भानुमान् इत्युक्ते सूर्यः, सूर्यः एव मे मम प्रकाशः। भानुः इत्युक्ते प्रकाशः। भानुः इति पदस्य अर्थः प्रकाशः। प्रकाशः अस्य अस्ति इति प्रकाशवान्, भानुः अस्य अस्ति इति भानुमान्, सूर्यः। भानोः मतु प्रत्ययं योजयित्वा भानुमत् इति प्रातिपदिकं सिद्ध्यति। भानुमत् इति तकारान्त शब्दः, भानुमत् शब्दः, भानुमान्, भानुमन्तौ, भानुमन्तः इति तथा धीवट् शब्दस्य अथवा बलवत् शब्दस्य शब्दरूपाणि भवन्ति, तद्वत् भानुमान्, भानुमन्तौ, भानुमन्तः इति। भानुमान् इत्युक्ते सूर्यः, सूर्यः इत्यर्थः। सूर्यस्य, सूर्यः खगः मित्रः अर्कः भास्करः अरुणः आदित्यः दिवाकरः प्रभाकरः दिनकरः रविः भानुः तरणिः सहस्रांश इति सविता इति अनेकानि नामानि सन्ति। अमरकोशे दत्ताः सन्ति पर्याय शब्दाः, अनेके शब्दाः सन्ति। न तु केवलम् अमरकोशे, आदित्य हृदय स्तोत्रे अपि अस्ति। आदित्य सविता सूर्य खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्व सहस्रार्ची सप्तसप्ति मरीचिमान् तिमिरोन्मत्तन शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरः तपोनो भास्करो रविः इति आदित्य हृदय स्तोत्रे अपि उक्तम् अस्ति सूर्यस्य अनेकानि नामानि। अतः अत्र अगनि दिवा भानुमान् एव मम प्रकाशः। दिवा भानुः प्रकाशते किल, येन प्रकाशेन विषयप्रकाशः भवति। अहं विषय पश्यामि, अहं पश्यामि, अहं विषयं पश्यामि, विषय दर्शनं करोमि, दृष्ट्वा ज्ञानं च प्राप्नोमि। इन्द्रियाणि पराञ्चि कानि, पराञ्चि भवन्ति किल, अतः शिष्यः पराक् पश्यति इत्युक्ते बहिः पश्यति, बहिः दृष्टिः एव अस्ति। अतः शिष्यः उक्तवान् सूर्यप्रकाशः भवति अगनि, अतः तदेव मम प्रकाशः इति। तव ज्योतिः किम्, अगनि मे अगनि भानुमान्, अगनि दिवा मे मम प्रकाशः भानुमान् भवति इति शिष्यः वदति। अत्र पश्यतु, अत्र आचार्यः प्रतिप्रश्नैः बहिः आरभ्य शनैः शनैः शिष्टस्य दृष्टिः आचार्येण अंतर्मुखीकृता भवति। अगनि इति भानुमान् इति आरभ्य शनैः शनैः आचार्येण अंतर्मुखीकृता भवति। कथम् इति पृच्छेत्, इदानीम् आचार्यः पृच्छति, अगनि भानुमान् प्रकाशः तव, रात्रौ तव प्रकाशः कः वदतु। रात्रौ इति पदमस्ति किल, तत् आचार्यस्य प्रति प्रश्नः। तव ज्योतिः किम्, अगनि मम ज्योतिः भानुमान्, रात्रौ तव ज्योतिः किम्। सूर्यस्य अस्तमनान्तरं प्रकाशः अस्ति वा, नास्ति। तत्र रात्रौ तव प्रकाशः कः, रात्रौ तव ज्योतिः किम् इति प्रश्नः। कस्य, आचार्यस्य। कृपया पश्यतु, किं ज्योतिः तव इति आचार्यस्य प्रतिप्रश्नः, शिष्यस्य उत्तरम् अगनि मे भानुमान्। पुनः आचार्यः प्रतिप्रश्नं करोति, रात्रौ तव ज्योतिः किं, तव ज्योतिः किम् इति अन्वयः कर्तव्यः। रात्रौ इति पदस्य पदेन, रात्रौ तव ज्योतिः किं वदतु इति आचार्यः पृच्छति। त्वं तु न तु शार्वरिकः गजवत्, शार्वरिकः इत्युक्ते नाक्टर्नल्, यु आर् नाट् नाक्टर्नल्। त्वं तु मनुष्यः न शार्वरिकः भवति, गजवत्।
रात्रौ प्रकाशं विना कथं विषयग्रहणं भवति, कथं पश्यति, त्वं कथं पश्यसि, अतः वदतु तव प्रकाशः कः, तव प्रकाशः कः इति इति आचार्यस्य प्रश्नः। शिष्यः झटिति वदति, पुनः झटिति वदति, रात्रौ प्रदीपादिकं मम ज्योतिः, मम प्रकाशः, रात्रौ प्रदीपादिकं, रात्रौ अन्धकारः एव अस्ति, सूर्यः नास्ति, प्रकाशं विना विषयदर्शनं न सम्भवति, किन्तु चन्द्रः अस्ति आकाशे, चन्द्रस्य प्रकाशः अस्ति, चन्द्रस्य ज्योत्स्नया विषयप्रकाशः भवति, तस्यां ज्योत्स्नायां मम विषयग्रहणं भवति, सम्भवति किल, अतः प्रदीपादिकं, दीप ज्योतिः, दीपः इत्युक्ते ज्योतिः, आदिपदात् चन्द्रः नक्षत्राणि इत्यादयः, यदि चन्द्रः भवति, किन्तु चन्द्रस्य किं भवति, कृष्णपक्षे क्रमेण चन्द्रस्य क्षितिः भवति किल, अमावास्यां तु नभसि चन्द्रः न प्रकाशते एव, यदा चन्द्रज्योतिः नास्ति तदा किं करोति, तदा अहं न दीपं ज्वालयामि, दीपं लैट् लैम्प्, दीपम्, अतः दीपादिकं प्रदीपादिकं, तेन प्रदीपप्रकाशेन मम विषयग्रहणं सम्भवति, आदिपदात् चन्द्रः नक्षत्राणि इत्यादयः, प्रदीपः प्रदीपः वा चन्द्रः वा नक्षत्राणि वा एव रात्रौ मम प्रकाशः, मम ज्योतिः, प्रदीपादिकम् इति आदिपदात्, आदिपदात् तैलदीपः भवतु, विद्युद्दीपः भवतु, काष्ठं प्रज्वाल्य येन यः दीपप्रकाशः लभ्यते तदपि भवतु, कोऽपि दीपः भवतु, येन प्रदीपादिकेन अहं विषयं पश्यामि, विषयग्रहणं करोमि, पदार्थज्ञानं प्राप्नोमि इत्यतः प्रदीपादिकम् एव रात्रौ मम ज्योतिः। आचार्यः शिष्यस्य प्रतिवचनं श्रुत्वा वदति, एवं स्यात्, एवं स्यात् इति आचार्यः उक्तवान्, सम्यक् उक्तवान् इति आचार्यः शिष्यस्य प्रतिवचनम् अङ्गीकृतवान्, सम्यक् उक्तवान् भवतु, अङ्गीकृत्य पुनः प्रतिप्रश्नं करोति, पुनः आचार्यः पृच्छति, पृष्टवान्, किं पृष्टवान्, रविदीपदर्शनविधौ किं ज्योतिः, रविदीपदर्शनविधौ किं ज्योतिः तव, वदतु, रविदीप, सूर्यस्य, रविः इत्युक्ते सूर्यः, सूर्यस्य दीपस्य वा चन्द्रस्य दीपस्य, सूर्यस्य दीपस्य वा चन्द्रस्य दीपस्य कस्यापि भवतु, तेषां प्रकाशनेन वस्तुदर्शनं सम्भवति किल, वस्तुदर्शनं कथं पश्यति, कथं वस्तुदर्शनं सम्भवति, सूर्यस्य दीपस्य वा चन्द्रस्य दीपस्य अथवा कोऽपि तैलदीपस्य तैलदीपस्य अथवा विद्युद्दीपस्य किमपि कोऽपि भवतु, तेषां प्रकाशनेन वस्तुदर्शनं सम्भवति, किन्तु यत् वदतु, त्वं केन रवेः सूर्यस्य दर्शनं करोषि, दीपस्य दर्शनं केन भवति, कथं रवेः वा दीपस्य वा कस्यापि भवतु दर्शनं, कस्यापि दर्शनं करोषि, तेषु दर्शनविधौ तव किं ज्योतिः, रविप्रदीपादिकं, प्रदीपादिक दर्शने तव कः प्रकाशः भवति, ज्योति कः भवति इत्युक्ते, रविदीपदर्शनादीनां प्रकाशनैः विषयदर्शनं सम्भवति किल, तस्य दर्शनं कथं भवति, रविदीपदर्शनविधौ कः ज्योतिः तव, रविदीपदर्शनादीनां प्रकाशनैः
तेषां प्रकाशकः अस्ति किल, तेषां प्रकाशनेन प्रकाशनैः एव विषयदर्शनं सम्भवति। तस्य दर्शनं कथं सम्भवति तव इत्युक्ते रवेः दर्शनं कथं करोति, दीपस्य दर्शनं कथं करोति, केन इन्द्रियेण करोति, तदेव आचार्यस्य प्रश्नः। दीपस्य दर्शनं केन भवति, सूर्यस्य दर्शनं कथं करोषि, त्वं कथं करोषि, इन्द्रियेण। येन इन्द्रियेण त्वं रविदीपादिकं पश्यसि, तदेव अर्थः। रविदीपदर्शनविधौ तव ज्योतिः किं, तव प्रकाशः कः इति आचार्यस्य प्रश्नः। त्वं सूर्यं पश्यसि, त्वं दीपं पश्यसि, कथं पश्यसि, तदेव अर्थः। रविदीपदर्शनविधौ किं ज्योतिः तव, कथं पश्यसि, कथं त्वं दीपं पश्यसि, कथम् अस्माभिः सूर्यस्य दर्शनं क्रियते, केन इन्द्रियेण, कर्णेन्द्रियेण वा, नासिकया वा, न, चक्षुरिन्द्रियेण, इन्द्रियैः नेत्राभ्यां रवेः दर्शनं सम्भवति, दीपस्य दर्शनं सम्भवति किल। कस्यापि दर्शनं कथं भवति, इन्द्रियैः। अतः आचार्यस्य प्रश्नं सम्यक् अवगम्य शिष्यः उत्तरं ददाति। रविदीपदर्शनविधौ किं ज्योतिः आख्याहि, आख्यामि इत्युक्ते उत्तरं, किं ज्योतिः इति आख्याहि वदतु इति प्रश्नः। शिष्यः वदति, मे चक्षुः, मम चक्षुः एव आख्याहि, आपूर्वक ख्या धातु, क्या इत्युक्ते वदतु इति, वदतु टेल्, आख्याहि लोट्लकार रूपम्। रविदीपदर्शनविधौ किं तव ज्योतिः आख्याहि वदतु, कथं रवेः दर्शनं सम्भवति, कथं दीपस्य दर्शनं सम्भवति तव, वदतु। शिष्यः वदति, मे चक्षुः, मम चक्षुः एव, मम चक्षुः, मे चक्षुः, मे इति मम चक्षुः अस्ति, चक्षुषा विषयदर्शनं सम्भवति। वयं नेत्राभ्यां पश्यामः किल, कथम् अस्माकं दर्शनं सम्भवति, केन इन्द्रियेण, चक्षुरिन्द्रियेण। चक्षुः विना, चक्षुषः प्रकाशं विना, यद्यपि बाह्य प्रकाशः अस्ति, एक्सटर्नल लाइट, किन्तु चक्षुः विना तत् विषयदर्शनं न सम्भवति किल। यथा अन्धजनैः विषयदर्शनं न सम्भवति, अतः चक्षुः एव मम प्रकाशः अस्ति, येन चक्षुषा अथवा चक्षुर्भ्यां नेत्राभ्यां, कति नेत्रे स्तः, द्वे किल, नेत्राभ्यां चक्षुर्भ्यां रविदीपादिकं, येन अहं पश्यामि। रविदीपादिक अथवा प्रदीपादिक रविदीपादिक प्रकाशनेन, रविप्रदीपादिक प्रकाशनेन विषयदर्शनं करोमि, रविदीपादिक प्रकाशनेन विषयदर्शनं करोमि। तत्र रविदीपादिकं तु बहिर्ज्योतिः, किन्तु चक्षुः अंतःकरणम्, इन्द्रियः, अतः चक्षुः एव ज्योतिः। रविदीपादिक प्रकाशनेन विषयदर्शनं करोमि, किन्तु रवेः दर्शनं, प्रदीपादिकस्य दर्शनं चक्षुषा एव सम्भवति, अतः चक्षुः ज्योतिः भवति, चक्षुः मम ज्योतिः भवति इति शिष्यस्य उत्तरम्। शिष्यः उत्तरं ददाति, चक्षुः मे, चक्षुः मम चक्षुः,
चक्षुः एव मम ज्योतिः मम प्रकाशः चक्षुषा एव विषयदर्शनं सम्भवति इति उक्तवान्। तं श्रुत्वा आचार्यः पुनः प्रश्नं करोति। तस्य निमीलनादिसमये किं ज्योतिः तव, कः प्रकाशः तव, वदतु। तस्य निमीलनादिसमये, तस्य इत्युक्ते चक्षुषः निमीलनादिसमये, when eyes are closed, चक्षुषा एव विषयदर्शनं, विषयः भवतु रविः वा प्रदीपः वा कोऽपि भवतु। यद्यपि रवेः दर्शनेन विषयदर्शनं सम्भवति, प्रदीपेन विषयदर्शनं सम्भवति, तथापि ते सर्वे भाग्यप्रकाशः। किन्तु चक्षुः विना तस्यापि दर्शनं न सम्भवति, सूर्यस्य वा दीपस्य वा। अतः चक्षुः एव मम प्रकाशः। श्रुत्वा आचार्य पृच्छति, तस्य निमीलनादिसमये तव किं ज्योतिः। यदा चक्षुषः निमीलनं भवति तदा तव ज्योतिः किं, वदतु। यथा सुषुप्तिसमये निमीलनं भवति किल, क्लोसिंग द आईज। सुषुप्तिसमये निमीलनं भवति, अथवा कस्याम् अवस्थायां चक्षुषोः निमीलनं भवति, कापि अवस्था भवतु। केचित् जनाः कथं स्वपन्ति, चक्षुषोः निमीलनम् अकृत्वा उन्मीलनस्थित्यामेव स्वपन्ति केचित् जनाः। Some people they sleep with their eyes open. अतः चक्षुषोः निमीलनं भवतु वा न भवतु, यदा त्वं स्वपिषि तदा किं ज्योतिः तव इति प्रश्नः क्रियते आचार्येण। प्रश्नस्य अर्थः यत् भवति, नेत्रं स्वयं न अपि पश्यति, नेत्रं स्वयं न अपि पश्यति, येन कारणेन नेत्रयोः दर्शनशक्तिः सम्भवति, सा का। तदेव आचार्यस्य प्रश्नः। निमीलनादिसमये यदा चक्षुषोः निमीलनं भवति, तत्समये तत् निमीलनं कृत्वा तत्र नेत्रयोः यद्यपि नेत्रयोः दर्शनशक्तिः अस्ति, तथापि सः सुप्तः भवति किल। यद्यपि दर्शनशक्तिः अस्ति तथापि सः सुप्तः। अतः सुप्तवान् कथं नेत्राभ्यां विषयग्रहणं करोति इत्युक्ते, नेत्रं स्वयं न पश्यति, येन कारणेन नेत्रयोः दर्शनशक्तिः सम्भवति अस्ति, अथवा सा का, येन कारणेन सा का। नेत्रं तु केवलम् इन्द्रियमेव किल, जडमेव, जडवस्तु एव नेत्रम्। अस्माभिः उच्यते, अहं नेत्राभ्यां पश्यामि, नेत्रं तु जडमेव, इन्द्रियत्वात् इन्द्रियं जडमेव। कथं जड इन्द्रियेण जडपदार्थ ग्रहणं सम्भवति। नेत्रं जडं, पदार्थः अपि पदार्थवस्तु अपि जडमेव। कथं जड इन्द्रियेण जडवस्तु ग्रहणं सम्भवति इत्युक्ते, मनः विना, अंतःकरणं विना। नेत्रं तु बाह्यकरणमेव, बाह्यकरणं जडं, केवलं बाह्यकरणेन एव विषयदर्शनं न सम्भवति, तत्र मनः भवति। अतः एव यत्र मनः भवति अंतःकरणं भवति, येन साहाय्येन एव अथवा इन्द्रियैः विषयग्रहणं
भवति। अतः मनः विना इन्द्रियव्यापारः न सम्भवति किल। यद्यपि इन्द्रियाणि सन्ति तथापि अन्तःकरणं विना इन्द्रियव्यापारः न सम्भवति। यथा सुषुप्त्यवस्थायां यद्यपि मनुष्यः चक्षुषोः निमीलनं कृत्वा वा सः स्वपिति सुप्तत्वात् अंतःकरणम् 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 यद्यपि अंतःकरणम् अस्ति तथापि अंतःकरणं कथं भवति। सुषुप्त्यवस्थायाम् अंतःकरणं से प्रकाशः इत्युक्ते अंतःकरणं विना सुषुप्त्यवस्थायाम् इन्द्रियव्यापारः न सम्भवति। यद्यपि इन्द्रियाणि सन्ति अंतःकरणमपि अस्ति किन्तु अंतःकरणस्य किं भवति सुषुप्त्यवस्थायाम् अंतःकरणमपि तत्र किं वक्तुं शक्यते अंतःकरणमपि सुप्तावस्थायामेव भवति। जागृतः पुरुषे एव अंतःकरणस्य जागरणं भवति। सुषुप्त्यवस्थायाम् इन्द्रियाणां तथा अंतःकरणस्य अपि तत्र लीनं भवति। अंतःकरणस्य लयः भवति सुषुप्त्यवस्थायां डॉर्मेंट। अतः अंतःकरणं नास्ति सुषुप्त्यवस्थायाम् इन्द्रियाणि अपि न सन्ति। मनः विना इन्द्रियव्यापारः अपि न सम्भवति। मनः विना अंतःकरणं विना यद्यपि सुप्तः पुरुषः चक्षुषोः निमीलनम् अकृत्वा एव स्वपिति तथापि मनः नास्ति इति कारणात् इन्द्रियव्यापारः न सम्भवति। अतः एषः बुद्धिमान् शिष्यः एतद् सम्यक् ज्ञातवान्। अतः सः वदति उत्तरं ददाति दीहि इति। चक्षुषः मम चक्षुः प्रकाशः अस्ति इति पूर्वम् उक्तवान्। अनन्तरं तस्य निमीलनादिसमये तव किं ज्योतिः इति आचार्येण प्रश्नः क्रियते। तस्य उत्तरं धीहि इत्युक्ते बुद्धिः एव मम प्रकाशः इति। बुद्धिः इत्युक्ते किं बुद्धिः अंतःकरणं मनः अंतःकरणम् इति उक्तवान्। बाह्यकरणानां प्रवृत्तिः कथं संभवति स्वयं न भवन्ति। अंतःकरणस्य साहाय्येन विना बाह्यकरणानां प्रवृत्तिः न भवन्ति किल। अंतःकरणस्य साहाय्येन विना बाह्यकरणानां प्रवृत्तिः न भवति। बाह्यकरणानां भावे अपि अंतःकरणाभावे बाह्यविषय ग्रहणं न सम्भवति। अतः बाह्यकरणानाम् इत्युक्ते इन्द्रियाणां बाह्यविषयग्रहण सामर्थ्यं तु अंतःकरण अधीनं भवति। अंतःकरणं विना बाह्यकरणानां विषयग्रहण शक्तिः न सम्भवति। अतः अंतःकरणं विना बाह्यकरणानां विषयग्रहण शक्ति असंभवात् अंतःकरणं धीः एव मम प्रकाशः इति शिष्येन उक्तम् अस्ति। धीः इति शिष्यस्य उत्तरम्। तत्रापि प्रश्नः क्रियते आचार्यस्य प्रश्नभानः न समाप्तः। आचार्यस्य प्रश्नभानः एकमेकं प्रति प्रश्नं करोति। प्रति उत्तरस्य प्रति प्रश्नं करोति आचार्यः। शिष्यस्य उत्तरं श्रुत्वा आचार्यः उत्सुकः भूत्वा प्रश्नः आचार्येण प्रश्नः क्रियते। आचार्यः प्रश्नं पृच्छति। शिष्यस्य उत्तरं श्रुत्वा आचार्यस्य आनन्दः आचार्यः आनन्दम् अनुभूतवान्।
उत्सुकः भूतवान् भूत्वा पुनः प्रश्नं करोति। अन्तिमप्रश्नः यत् अन्तिमप्रश्नं करोति। अन्तिमप्रश्नम् आचार्यः करोति, तत्तु शिष्यः न ज्ञातः, न ज्ञातवान्, न जानाति, शिष्यः न जानाति। तदेव अन्तिमप्रश्नः। तद्विज्ञानार्थमेव शिष्येन आचार्य उपासनं कृतम्। अतः अन्तिमप्रश्नं करोति आचार्य, तदेव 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 उपदेशः। उपदेशसमयः आगतः इदानीं। सः आचार्यः पृच्छति, धियोगदर्शने ज्योतिः किं तव? धियो धियः, क्षम्यतां, धियः न तु धियोः, धियः दर्शने, धियो दर्शने, धियः दर्शने तव किं ज्योतिः, तव किं प्रकाशः? धियः, धियः इति धीः, धियो, धियः बहुवचनं, बुद्धिः अथवा धियः इति षष्टि, षष्टि एकवचनं। धियः दर्शने किं जो बुद्धेः दर्शने तव किं ज्योतिः, कः प्रकाशः? पश्यतु, बुद्धिः, बुद्धिः अपि दृश्यपदार्थः एव किल? कथं वक्तुं शक्यते बुद्धिः दृश्यपदार्थः इति? बुद्धिवृत्तेः, अन्तःकरणवृत्तेः दर्शनं करोति किल? बुद्धिवृत्तेः दर्शने किं ज्योतिः तव? तदेव प्रश्नः। बुद्धिवृत्तिं बुद्धिवृत्ति ज्ञानं भवति किल? इत्युक्ते बुद्धिवृत्तेः दर्शनं भवति। बुद्धिवृत्तेः दर्शने तव ज्योतिः किं वदतु? या वृत्तिः बुद्धौ उत्पन्नः भवति ता दृश्यते एव किल? तस्य तस्य दृश्यमानत्वम् अस्ति, ज्ञातुं शक्यते, अतः एव ज्ञातुं शक्यते, वृत्तिज्ञानं भवति। यथा इन्द्रियव्यापारैः भाग्यवस्तु पदार्थज्ञानं भवति, तद्वत् अन्तःकरणवृत्तेः ज्ञानं दर्शनं सम्भवति, भवति एव किल? भाग्यविषये विषयाः दृश्याः भवन्ति, अन्तःकरणे वृत्तयः दृश्याः भवन्ति। दृश्यमानत्वात् प्रकाशः आवश्यकः। यथा भाग्यविषयाः दृश्याः, दृश्यमानत्वात् यथा भाग्यविषये प्रकाशः आवश्यकः, तथा अत्रापि अन्तःकरणवृत्तयः दृश्याः, दृश्यमानत्वात् प्रकाशः आवश्यकः। कः सः प्रकाशः? तत् किं ज्योतिः, किं ज्योति तत् इति आचार्येण पृष्टं भवति। तस्य प्रतिवचनम् अहम् इति शिष्यः उक्तवान्। धियो दर्शने किं तव ज्योतिः? तत्र अहम्। धियः दर्शने किं ज्योतिः तव वदतु इति आचार्यस्य प्रश्नः। शिष्यः वदति, अहमेव बुद्धिवृत्तेः अपि प्रकाशः अस्मि, अहमेव ज्योतिः, न तु मम अहमेव ज्योतिः। पूर्वम् उक्तवान् मम चक्षुः, मम अन्तःकरणम् इत्यादयः, किन्तु अत्र अहं प्रकाशः अस्मि, प्रकाशस्वरूपः अस्मि। मया एव बुद्धिवृत्तेः प्रकाशः भवति। बुद्धिवृत्तेः प्रकाशः मया एव सम्भवति। तच्छ्रुत्वा आचार्यः उक्तवान्, अतो भवान् परमकं ज्योतिः इति। शिष्यः सम्यक् अवगतवान्। अतः आचार्यः उक्तवान्, हे शिष्य, हे प्रिय शिष्य, हे सौम्य, यथा उपनिषदि दृश्यते, हे सौम्य, अतः भवान् एव परमं ज्योतिः, परमकं ज्योतिः, त्वं तत् असि, त्वमेव तद्वस्तु येन सर्वस्य प्रकाशकत्वं भवति। सूर्यस्य प्रकाशकत्वं, रविदीपादिकस्य प्रकाशकत्वं,
चक्षुषः प्रकाशकत्वं, दियः प्रकाशकत्वं, सर्वस्य प्रकाशकत्वं येन भवति तत् त्वम् एव। येन ज्योतिषा सर्वस्य प्रकाशकत्वं संभवति तत् त्वमसि, तत् ब्रह्म त्वम् असि, जगत्कारणं ब्रह्म त्वम् असि। चक्षुधामसु यद्भोग्यं भोक्ता भोगश्च यद्भवेत् तेभ्यः विलक्षण साक्षी चिन्मात्रोऽहं सदाशिवः इति येन उपनिषदि उक्तम्, आचार्येण उक्तं तत् त्वमसि, त्वं साक्षी चैतन्यं चिन्मात्रः सदाशिवः इति। अहम् आत्मा इति, अहम् आत्मा मया एव सर्वस्य प्रकाशकत्वं संभवति। अतः आत्मज्ञानम्, अहम् आत्मा सच्चिदानंद आत्मा इति स्वरूपस्य प्रतिपादनं क्रियते। अत्र वदतु आत्मज्ञानेन किं प्रयोजनं, किं प्राप्यते, किं फलमिति पृच्छेत्। जागृत्स्वप्न सुषुप्त्यादि प्रपञ्चं यत् प्रकाशते तद् ब्रह्माहमस्मि इति ज्ञात्वा सर्वबन्धैः प्रमुच्यते इति कैवल्य उपनिषदि उक्तमस्ति। तद् ब्रह्म अहमस्मि इति ज्ञात्वा सर्वबन्धैः प्रमुच्यते, सर्वबन्धैः प्रमुच्यते इत्युक्ते मोक्षः, मुक्तः भवति। अतः आचार्यस्य, इदानीम् अत्र आचार्यस्य तद् त्वं, तत् वस्तु, तद्वस्तु त्वम् इति, त्वमेव तत् ब्रह्म इति आचार्यस्य उपदेशं श्रुत्वा, वचनं श्रुत्वा, उपदेशवचनं श्रुत्वा ज्ञात्वा सम्यक् अवगम्य शिष्यः उक्तवान् तदस्मि प्रभो इति। ये प्रभो, ये गुरो, तज्ज्योतिः अहम् अस्मि। आचार्येण उक्तं तत् त्वम् असि, तत् ब्रह्म अहम् अस्मि इति शिष्यः वदति। इत्युक्ते शिष्यः सम्यक् अवगन्तवान्। तद्ब्रह्म जगत्कारणं ब्रह्म अहमेव ज्योतिः, मया एव सर्वस्य प्रकाशकत्वं भवति इति। अहं साक्षी, अहं स्वप्रकाशचैतन्यं, येन सर्वस्य प्रकाशः भवति इति तदस्मि अहं प्रभो। यथा दृक् विवेक विद्यारण्य मुनिना उक्तमस्ति, रूपं दृश्यं लोचनं दृक्, तदृश्यं द्रक्तमानसम्, दृश्यादिवृत्तयः साक्षी दृगेव न तु दृश्यते। रूपं वस्तुनः रूपं दृश्यं भवति, कथं? लोचनं, तत्र लोचनं नेत्रं दृक् भवति, नेत्रं दृक् रूपं दृश्यं, किन्तु नेत्रमपि दृश्यं भवति, नेत्रमपि दृश्यं भवति जडत्वात्। नेत्रमपि दृश्यं भवति किल, नेत्रमपि दृश्यं भवति, तत्र दृक् मानसम् अन्तःकरणं भवति, मनसि एव वृत्तयः भवन्ति, तदपि दृश्याः भवन्ति। तत्र साक्षी दृक् भवति, तत् साक्षी चैतन्यम् अहमेव, अहं साक्षी चैतन्यम्, अहं सर्वदा दृक् एव, अलुप्त दृक्, कदापि न दृश्यते, कदापि न दृश्यते, अहं दृक्, ज्योतिः, ज्योतिस्वरूपः अहम् इति आचार्येण उक्तमस्ति। तदेव कठोपनिषदि अपि उक्तं, यत् आचार्येण अत्र येन प्रकारेण प्रतिपादितं भवति तत् इन्द्रियेभ्यः पराह्यर्ताः, अस्माभिः दृष्टं कठोपनिषदि, इन्द्रियेभ्यः पराह्यर्ताः अर्थेभ्यः परं मनः, मनसस्तु परा बुद्धिः, बुद्धेरात्मा महान् परः इति। मगतः परम् अव्यक्तम्, अव्यक्तात् पुरुषः परः, पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः इति कठोपनिषदि यत् उक्तं तदेव गीतायामपि श्लोकरूपेण भगवद्गीतायां 3. अध्याये भगवता वस्तु प्रकटनं कृतमस्ति। इन्द्रियाणि पराण्यागुः,
इंद्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तुतः इति तद्वत् अत्रापि भाग्य प्रकाशन रूप प्रकाश भाग्य प्रकाशक रूप भानुमान भानु सूर्य भानुमान इति आरभ्य अंतिमे वास्तविकतया किं ज्योतिः इति उक्ते अहमेव ज्योतिः आत्मा एव ज्योतिः इति समाप्तवान्। अहमेव वस्तु प्रतिपादनं कृतवान्। अहमेव तद् ज्योतिः ज्योतिषां ज्योतिः आत्मानं विना अन्य प्रकाशः अप्रकाशः एव। आत्मा तु स्वप्रकाशः। स्वप्रकाशम् इत्युक्ते किम्? वेदान्तसारे अपि मया उक्तं स्वेतर अप्रकाशत्वे सति स्वेतर सर्वप्रकाशकत्वं तदेव स्वप्रकाशम् इत्युक्ते स्व भिन्नान् अर्थान् प्रकाशयति स्वभिन्नैः पदार्थैः न प्रकाश्यते। आत्मा स्वप्रकाशः स्वप्रकाश चैतन्यं तदेव मुण्डके तथा कठोपनिषदि अपि उक्तं न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति किल। स्वप्रकाश आत्मा भाति सर्वाणि अनुभान्ति भानुमान् भान्ति रविदीपादिकं भान्ति दियः दीहि भान्ति दीहि भाति चक्षुः भाति दीहि भाति किन्तु सर्वाणि एतानि सर्वाणि अनुभान्ति स्वप्रकाश आत्मा भाति। अहमेव ज्योतिः सर्वेषाम् अंतर्ज्योतिः बहिर्ज्योतिः प्रत्यक् ज्योतिः परात् परः ज्योतिर्ज्योतिः स्वयं ज्योतिः आत्मज्योतिः शिवोऽहम् शिवोऽहम् शिवः अस्मि अहम् इति शंकर भगवत्पादैः निधिव्यासरूपेण कृतः श्लोकः अस्ति। प्रातः प्रतिदिनम् उत्थाय प्रतिदिनं प्रातः उत्थाय स्मर्तव्यः श्लोकः एषः निधिध्यासितव्यः श्लोकः कृत्वा कृत्वा कालेन अस्माकमपि वयमपि आत्मनिष्ठावन्तः भवामः इति प्रार्थनां कृत्वा अद्य कक्षायाः समाप्तं कुर्मः। एकश्लोकी समाप्तः भवति। एकेन श्लोकेन एव वस्तु प्रतिपादनं सम्यक् कृतवान् आचार्य शंकर भगवत्पादाः। अतः अस्य लघुतम प्रकरणस्य ग्रन्थस्य समाप्तः भवत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः जी। धन्यवाद शरण जी। धन्यवादः। Very nice tea. धन्यवादः। Yes, Yeah, yes, I very hope all we of nice. could you enjoy that. Yeah. can follow. Yes, You are जी. Yeah, I yeah. think Yeah, Also, Yes, yeah, we very can follow. much. follow. धन्यवादः। धन्यवाद शरण। संतोषं संतोषः अति सन्तोषः। Yeah. मया पूर्वम् उक्तं किल डिसेम्बर् मासान्तरे सर्वैः संस्कृतेन एव सम्भाषणं करणीयमिति। सम्भाषणं भवतु अथवा श्रवणं भवतु किमपि भवतु संस्कृतेन एव कर्तव्यम् इति मम प्रतिज्ञा आसीत्। अतः यदि भवन्तिः सर्वैः सम्यक् अवगम्यते मम अतीव सन्तोषः। श्रुत्वा मम अतीव सन्तोषः अपि भवति। धन्यवादः। पुनः एकवारं धन्यवादः। धन्यवाद जी। धन्यवाद जी। धन्यवादः।